श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवामनमव्ययं विवस्वान्मनमे प्राह मनोरिक्वाप्तने ब्रवीत् एवं परम्परात्ममिमं राजर्षयो विदुः सकाले निर्ममहता योगो नष्टं परन्तप स एवायं नयतेत्या योगप्रोक्तं पुरातनः भक्तोऽसि मे सकचेति रहस्यं मेकदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमवदौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि कर्माणि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेदं परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं त्वामधिष्ठाय सम्भवात्मा ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानधर्मस्य तदा ज्ञानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृता धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्या एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेधिसोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रितः भव ज्ञानतपसा भूता मद्भागमागतः ये यतां प्रपद्यन्ते तत्त्वदैव भजाम्यहं मम वर्तानुवर्त्यन्ते मनुष्य पार्थ सर्वशः सांशतं कर्माणां सिद्धि यजन्ता तदेवतः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारममिमां विद्यकर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफलेषु इति मां योऽभिजानाति कर्मभिर्न स बद्धते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहितः तत्ते कर्म प्रमेक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मण्यो ह्यपि बोधव्यं च विकर्मयः अकर्मणश्च बोधव्यं गहना कर्मणो गति कर्मण्यकर्मयः पश्येद कर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्ताग्रस्तकर्मकृत् यस्य सर्वे समारम्भा भावसङ्कल्पवर्जितः ज्ञानाग्निदग्धकर्माणं तमहु पण्डितं बुधः यत्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीयत चित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन् प्राप्नोति किल्बिषं तदच्छालाभसन्तुष्टो द्वन्द्वातीतविवस्वरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञयाचरतः कर्म समग्रं प्रलीयते ब्रह्मार्पणं ब्रह्महवे ब्रह्मणो ब्रह्मणाहुतं ब्रह्मैव तेन गतव्यं ब्रह्मकर्मसमानिना दैवमेव परे यज्ञं योगिना पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुहति श्रोत्रादीनिन्द्रियानन्ये
संयमाग्निषु जुहति सद्दादीन् विषयानन्ये इन्द्रियाग्निषु जुहति सर्वाणि इन्द्रियकर्माणि ज्ञानकर्माणि च परे आत्मसंयमयोगाग्नौ जुहति ज्ञानदीपिते द्रव्ययज्ञसपो यज्ञ योगयज्ञस्तथा परे स्वार्थयज्ञयज्ञश्च ततः संस्थिता वृतः अपाने जुहति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्धौ प्राणायामपरायणः अपारे नियतं हरः प्राणं प्राणेषु जुहति सर्वेषेते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञशिष्टामृतभुजो यान्ति धम्मा सनातनं नायं लोकोऽस्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयं ज्ञानयज्ञः परन्तप सर्वं कर्मखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानेनस्तत्त्वदर्शिनः